सञ्चवरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पसुगन्धकं रक्तवासं रक्तगन्धां रक्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये। यशसा ज्वलन्तीं श्रियं लोके देवशिष्टां दारां तां पत्नीं शरणमहं प्रपद्ये। अलक्ष्मीर्मे दृश्यतां त्वां वृणे। आदित्यवर्णे तपसमघयातो वनस्पतिस्तमवृक्षोऽथ बिल्वः तस्य फलानि तपसां सन्तु भाग्यान्तरायाश्च बाह्या लक्ष्मीः। उपैतु मां देवश्च प्रादुर्भूतोऽस्मिरास्तेऽस्मिन् चेत् वृद्धिं लक्ष्मीर्नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान् निर्मृतमे गृहात्। गन्धद्वारान्तरार्चानिष्पुष्टाङ्गलेखनीः ईश्वरीं सर्वभूतानां तामिहो वक्ष्ये प्रियं। श्रीर्मे भजतु लक्ष्मीर्मे रक्षतो नमः। कामनापूतिं वाचस्पत्यमशीमहे।